श्री गणेशाय नमः। पञ्चाशीतितमं दशकम् 85। जरासन्ध शिशुपाल च वधः। ततो मगध भूभृता चिरनिरोध संक्लेशितम् शताष्टकयुतायुतद्वितयमीश भूमिभृता अनाथ शरणायते कमपि पूरुषं प्राहिणोत् अयाचतमागध क्षपणमेव किं भूयसा यियासुरभिमागधं तदनु नारदोदीरितात् युधिष्ठिरमखोद्यमादुभयकार्यपर्याकुलः विरुद्धजयिनोध्वरादुभयसिद्धिरित्युद्धवे शशंसुषि निजैः समं पुरमियेथ युधिष्ठिरीम् अशेषदयितायुते त्वयि समागते धर्मजः विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्नहः भक्तदासायितम् भवन्तमयि मागधे प्रहितवान् स भीमार्जुनम् गिरिव्रजपुरं गतास्तदनु देवयूयन्त्रयः यया च समरोत्सवं द्विजमिषेण तम् मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष्य सह जिष्णुना त्वमपि राजयुध्वा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरसस्सुतं पवनजेन निष्पाटितम् विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां विदेशिथ गतस्पृहानपि च धर्मगुप्त्यै भुवः प्रचकृषि युधिष्ठिरे तदनुराजसूयाध्वरम् प्रसन्नभृतकी भवत् सकलराजकव्याकुलम् त्वमप्ययि जगत्पते द्विजपदावने जादिकम् चकर्ध किमु कथ्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमग्र्यपूजा विधिं विचार्य सह देववागनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ ततत्सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभाजयति को जडः पशुपदुर्दुरूटं वटुम् इति त्वयि स दुर्वचो विततिमुध्वमन्नासनात् उदापतदुदायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरोदनुजदारिणा स्वारिणा जनोस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया स परमेकतामधृतयोगिनां दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनः ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलः स तु सुयोधनो धृतमनः सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत् तदा हसितमुत्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दन मरुत्पुरी निलय पाहि मामामयात्। सर्वत्र श्री गोविंद नाम संकीर्तनं गोविंद गोविंद।